देवी सर्वतेषु बुद्धि रूपेण संसिता नमतस्य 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 नमो नमः। या देवी सर्वतेषु निंद्रा रूपेण संसिता नमतस्य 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 नमो नमः। या देवी सर्वतेषु शुद्धा रूपेण संसिता नमतस्य नमतस्य नमो नमः। या देवी सर्वतेषु छाया रूपेण संसिता नमतस्य नमतस्यै नमो नमः। या देवी सर्वतेषु शक्ति रूपेण संसिता नमतस्यै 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 नमो नमः। या देवी सर्वतेषु तिष्णा रूपेण संसिता नमतस्य नमतस्यै नमतस्यै नमो नमः। या देवी सर्वतेषु शांति रूपं संसिता नमतस्य नमतस्य नमतस्यै नमो नमः। या देवी सर्वतेषु जाति रूपं संसिता नमतस्य नमतस्य नमतस्य।